गच्छति अवज्ञा भोगस्य अनभिप्रेतत्वं मन्यमाने तत्रापि भुक्तभोगामिति तदष्टदोषेण परित्यक्तेति ज्ञायते। अतएव तदपेक्षा सर्वस्य न तस्य कस्यचिदपेक्षा सर्वेषामेव सेवकत्वात् उपेक्षामपि। तर्हि विगतरूपेण किमिति तिष्ठतीति आशंक्या यस्य अनवद्याचरितमिति। यस्य महादेवस्य अनवद्यम् आचरितं सर्वविषयत्यागेन स्व आत्मचिन्तनोपम मनीषिणो बुद्धिमन्तो मोक्ष उपायान्विषे अतएव अविद्यापटलं विवशवो अविद्याभेदनार्थं प्रवृत्ताः आचरितं भ्रमन्ति। नहीं महादेव आद्य मनुष्यो न तिष्ठेत् तावत् कस्यचित् ज्ञानं भवति। अतएव भगवान महादेव नित्य निवृत्तार्थमपि लोकार्थं पिशाचर्यम् आचरति। मतान्तरे महान् हीनभावं प्राप्नोति चेत् तदा मुच्यते समभावे संसार उत्कर्ष अहंकारहीनभाव। अतः सतां स्वयं तथा भूतापि शिक्षका इति गतिर्भवति। उपदेष्टा फलं वा देवोत्तमत्वं पिशाचर्यामेव उपकर्ष एवं मनुष्य गो मृग कवचार्थं कर्तव्येति उपदेश। एवं लोके निंदितो महादेव कथमेवं स्तूयते तथा हसन्ति। तत्पदं गन्तुम् अशक्यं तं हसन्ति निन्दन्ति इति अर्थः। यस्य सर्वकालार्थं प्रवृत्तस्य आचरितं सुदुर्भगा इति च भाग्यरहितः सर्वोऽपि स समानं दृष्ट्वा स विलक्षितं वास्तव तद्विपरीतं तु हसति तद्वैलक्षण्यः स इति पुनर्ज्ञान आत्मनां तदा आत्मतत्त्वस्य अन्यत्र अज्ञा बहिर्मुखः। अतएव अविदुष सम्यक् विहितं भगवच्चरित्रं न जानन्ति। वैलक्षण्यम् अभिनिवेशेव निन्दायां हेतु इति निन्दिकानां विषयाभिनिवेशः आयुर्वेदि। वस्त्राणि उष्णिकादीनि माल्यानि पुष्पाणि आभरणानि कनकादीनि अनुलेपनानि चन्दनानि चत्वारि ते पदार्था देहोपलायन हेतु। ये पुनः तदुपलालका ते देहाभिमानिनः इति निश्चितम्। वस्तुतः स्वयं देह स्वभोजनम् घ्रामेव तेषां मरणं सम्भवात् न गृह्यादीनं ग्रहणं केवलं फलानि धर्मो वा भवेदिति तन्निवृत्त्यर्थमास्व आत्मदैवम्। स्वपदेन भगवत्तत्वेन तदधिष्ठातृत्वेन उपलायनं व्यावर्तितम् अन्यथा भोगे आत्मनीति पक्षो विरुद्धे। ननु महादेवस्य पिशाचर्यां किमिति एवम् अभिप्रायं कल्पते। शाप पिशाचत्वं जातमिति कथं न उच्यते आशंका ब्रह्मादयेति। भवेदेतं देवं यद उत्कर्ष हेतु न स्यात् सर्वोत्कृष्टलोके ब्रह्मादय ते येन महादेवेन कृता मर्यादा मोक्षमपि व्याप्य वर्तन्ते सेतुरूपा तेषां परिपालकम्। आज्ञाकारिण इत्यर्थः। इदं च विश्वं यत् कारणं या माया कारणं यस्य सा माया आज्ञाकारिणी। आज्ञां चेत् प्रयते तदा माया महादेव भोगार्थं ब्रह्माण्ड कोटिषु एवं विश्वकारणं विश्वप्रवर्तकान् च यो नियमयति तस्य पिशाचर्यां विलम्बनमेव अनुकरणम्। तथा ब्राह्मणा कौतुकाविष्ट पिशाचादिवेशान् करोति तदपि तस्य अनुचितम्। अतो विमोमा न ततो अन्य कश्चित् महान् अस्ति। विलम्बनेन यः रसयुक्तं कुर्यात् तथापि करोति इत्यार्थे तदा होति। एवं महादेव भक्तं महादेव गुणकथनेन तत्परां करिष्यामीति कुते अपि श्रोत्रे सा उद्गतकामा न निवृत्ता झादित्यः एवमिति। वाचनिकेव प्रतिकार करना स परित्यज्य कायिकं व्यापारं कुर्वन्ति स च वक्तव्यं तदुक्तो अर्थो न बुध्यति। एवं भर्ता सम्यक् वादेव कृते संवादे वा कृते सम्यक् विदिते जाते सति वा तथापि मन्मथो मथिता आशया अवासो जगः। एवं धाष्टं वृषया भवति इति तद्दृष्टान्त ब्रह्मर्षयति च क्षोभकरणं मारणं च निवारयति। वस्त्रग्रहणेन क्षोभो अज्ञातो भविष्यति वासो जगः। इन्द्रियमन्थनं विवेकदर्याद्यानोत्पादकर्थम् एकान्तत्वाद्धतोत्पाद च तथा भावतः। एवं तया कृते यज्जातं जलः स विदिते अथेति वचनं भावाद्यार्थं भार्यात्वादपि तदिच्छापनं विकर्मणं कर्मनाशे कालकृतं विदित्वा दिष्टाय कालाय नत्वा गति अर्थ कर्मणे द्वितीया चतुर्थ विधानान् दिष्टायति चतुर्थी। रहस्य एकांत अग्निहोत्र ग्रहं परित्यज्य
ग्रहांतर्यते वैदिक प्रकारेण गर्भधान प्रकारेण अंतयार सौपविवेश हेतु आश्चर्येण महत्व विकर्मणि प्रवृत्ति एवं गर्भधानं कृत्वा अथोपस्पृश्यति अत्रापि भिन्न क्रम प्रायश्चित्तार्थ काम भावार्थार्थेव सलीलम् उपस्पृश्यति ज्ञात्वान् प्राणायामादि देहो दोषानिति दोष भावार्थं प्राणानां यस्य भाग्यत स निर्व्यसनाद्य कृत्वा ध्यायति भगवत् चरणारविंदम ज्ञान मार्गानुसारेण ब्रह्म ज्योति सर्व प्रकाशकम विरजम अविद्यानाशकम ध्यायन जगाति प्रणवार्थम ध्यायन प्रणवम जगाति एवं ऋषे प्रायश्चितम मुक्त्वा तस्यापि यतो उचितम अपराधम हम प्रायश्चितमः देति इति तु शब्द पूर्वभावं व्यावर्त्यर्थम कर्मण्यवद्यम कर्मावद्यम अग्निहोत्र मध्ये निंदितम करणम तेन विदिता अन्यतो न विदितम अतः तेन प्रसिद्धेन अपराधेन विदिता सत्य उपसंगम्यम अभ्याभाषते इति संबंधः भारतीति संबोधनं ब्रह्मा भावय भ्रांत एव परम एक विदम मन्यते पुरकत्वान् भाव्यार्थम ज्ञानांच विप्रसिद्धम् अधोमुखी सांकांत भावय निषिद्ध चना भावय न तस्मुत्ता उक्त प्रायश्चित्तम् अंगत्वान् कालस्यापि न साक्षात् धर्म हेतुकम् अतः अकाले कुतो गर्भ अकृतो भवति एवं अकाले कुतो गर्भो अकृतो भवति तथा केवलं कालस्य न बाधकत्वमिति कर्म स्वभाव